शोकवागवृताब्दिन्दो शोनकाद्यखिलेष्टदः भक्तिप्रवर्तकस्त्राता व्यासचिन्ताविनाशकः सर्वसिद्धान्तवागात्मा नारदाद्यखिलेष्टदः अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः मुक्तोपसृत्यः पूर्णात्मा मुक्तानां भक्तकार्येकनिरतो द्रोण्यस्त्रविनिवारकः भक्तस्मयप्रणेता च भक्तवाक्परिपालकः ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः आसन्नहितकर्ता च मायाहितकरः प्रभुः उत्तराप्राणदाता च ब्रह्मास्त्रविनिवारकः सर्वतः पाणवपतिः परीक्षिच्छुद्धिकारणम् गुहात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः कुन्तिस्तुष्टिप्रसन्नात्मा परमाद्भुतकार्यकृत् भीष्ममुक्तिप्रदस्वामी भक्तमोहनिवारकः सर्वावस्थासु संसेव्यः समः सुखहितप्रदः कृतकृत्य सर्वसाक्षी भक्तश्रीरतिवर्धनः सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक् अनन्यपुरुषस्वामी द्वारकाभाग्यभाजनम् बीजसंस्कारकर्ता च परीक्षिज्झानपोषकः सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः सन्मार्गरक्षको नित्यं विदुरप्रीतिपूर्वकः लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः पाणवानां मोक्षदाता परीक्षिद्भाग्यवर्धनः कलिनिग्रहकर्ता च धर्मादीनां च पोषकः सत्सङ्गजानहेतुश्च श्रीभागवतकारणं प्राकृतादृष्टमार्गश्च